गायत्री माताभ्यो ओम नमः सुरा सावित्री गायत्री माताभ्यो स्वाहा इदं गायत्री माताभ्यो ओम नमः इतिभ्यो नमः सावित्री देवाय स्वाहा इदं गायत्री माताभ्यो ओम वेद माताभ्यो नमः स्वाहा इदं वेद माताभ्यो ओम नमः सरस्वती वेद माता आदिशक्तिभ्यो नमः स्वाहा इदं आदिशक्ति ओम नमः सरस्वती देवीभ्यो नमः स्वाहा इदं गायत्री सरस्वती सावित्रीभ्यो ओम अग्रपूज्य श्री गणेशाय नमः स्वाहा इदं गणेशाय ओम वक्रतुण्ड महाकाय सूर्यकोटि समप्रभं निर्विघ्नं कुरु मे देवः सर्वकार्येषु सर्वदा। ओम नमः अग्रपूज्य श्री गणेशाय नमः स्वाहा इदं अग्रपूज्यं गं गं गणेशाय स्वाहा इदं गणेशाय। ओम नमः नारायण देवताय स्वाहा नारायणं तद्विष्णु परमं पदं सदा पश्यन्ति सुरहं दिव्ये चक्षुराजाय। ओम विष्णवे नमः क्लीं कृष्णा गोविन्दाय मोहि सुगन्धे पुष्टिवर्धनम् उर्वारुकमे बन्धनात् मूर्तिर्मुख्यममृतात्। हरि ओं नमः शिवाय नीलकण्ठेश्वराय स्वाहा महामृत्युञ्जयाय। ओं नमः वृषभारूढाय स्वाहा इदं वृषभारूढाय। ओं नमः दुर्गाय स्वाहा इदं स्थानेश्वरी नमस्तुभ्यं रूप्य सुखं प्रदायिनी स्थान कामं प्रदे देवी सदा मंगलकारिणी। हे ग्राम देवता कुल देवता इष्ट देवता मा स्थानेश्वरी नमस्तुभ्यं रूप्य सुखं प्रदायिनी स्थान कामं प्रदे देवी सदा मंगलकारिणी मा चंडी दुर्गाय स्वाहा। सकाल भुक्या होचे ओम नमः सहस्रांशो तेजरासु जगत्पते अनुकम्पाद्भक्त्या सूर्यनारायणभ्यो स्वाहा इदं सूर्य विरञ्चि नारायणभ्यो नमः। ओम सुलोका भव ओम ग्राम देवताय स्वाहा इदं ओम कुल देवताय स्वाहा इदं ओम इष्ट देवताभ्यो नमः स्वाहा इदं। ओम नमः रवि महाग्रहाय स्वाधिप्रत्याधिदेवताय स्वाहा इदं ओम चंद्र महाग्रहाय स्वाहा इदं ओम मंगल महाग्रह देवीभ्यो स्वाहा इदं ओम बुध महाग्रह देवीभ्यो स्वाहा इदं ओम बृहस्पति महाग्रहभ्यो स्वाहा इदं ओम शुक्र महाग्रहभ्यो नमः स्वाहा इदं ओम सन्नो देवीर्विष्णुं भवन्तु पिता सुन्दरं समर्थनं ओम नीलाश्रम च प्रेक्ष्य विष्णु महाग्रह छायां गर्भशुद्धि वन्दे भक्त्या शनिश्चरं। ओम नमः शनि महाराजाय नमः स्वाहा इदं शनि महाराजाय। ओम काण्डात् काण्डात् पुरहिन्ति पुरुषशैवानं दुर्मिनं सहस्रं सत्यनश्चम्। ओम राहु महाग्रहाय नमः सिंहकासुताय। ओम स्वाधिदेवता प्रत्याधिदेवताय स्वाहा इदं प्रत्याधिदेवताय। ओम नमः केतु महाग्रहाय स्वाहा इदं केतु महाग्रहाय। ओम अष्टादश मातृगणदेवताय स्वाहा इदं अष्टादश मातृगणाय। ओम दश दिगपालभ्यो स्वाहा इदं दश दिगपालं 7 12 15 27 नक्षत्राय 11 करणं 12 राशि 24 पक्ष षड् ऋतु नवदा भक्तिभ्यो अनंतकोटि वैष्णवाय नमः। अपना।